चिदाकारो धाता परमसुखदपावनतनुर्मुनीन्द्रैर्योगीन्द्रैर्यधिपति सुरेन्द्रैर्हनुमतः सदा सेव्यपूर्णो जनकतनयाङ्गसुरगुरु रमानाथो रामो रमतु मम चित्ते तु सततम्। मुकुन्दो गोविन्दो जनकतनया लालितपदा पदं प्राप्त यस्याधमकुल भवा चापिस्य बरी परातीतो गम्यो विमलधिषणैर्वेदवचसा रमानाथो रामो रमतु मम चित्ते तु सततम्। धराधीशो धीरसुरनर पराणां रघुपति किरीटी केयूरी कनककपिशशाभितवपुः समासीनपीठे रवि शतनिभेष्यान्तमनसो रमानाथो रामो रमतु मम चित्ते तु सततम्। वरण्येशारण्यकपिपति सभाचान्तविधुरो ललाटे काश्मीरो रुचिरगतिभङ्गस्य शिमुखा नराकारो रामयतिपति नुत संस्कृतिहरो रमानाथो रामो रमतु मम चित्ते तु सततम्। विरूपाक्षकास्यामुपति सति यन्नानुशिवदम् सहस्रं यं नाम्नां पठति गिरिजा प्रत्युष शिवै कलौके गायन्तीश्वर विधिमुखायस्य चरितम् रमानाथो रामो रमतु मम चित्ते तु सततम्। परो धीरो धीरो नरकुल भवश्चासुरहार परात्मा सर्वज्ञो वरसुरगणैर्गीतसुयाशा अहल्या शापघ्नशरकर अजः कौळीकसखा रमानाथो रामो रमतु मम चित्ते तु सततम्। ऋषिकेशशौरीधरणी धरधारी मधुरिपु रूपेन्द्रो वैकुण्ठो गजरिपुहरस्तुष्टमनसा बलिध्वंसी वीरो दशरथसुतो नीतिनिपुणो रमानाथो रामो रमतु मम चित्ते तु सततम्। कविसौमित्रीड्यकपट मृगघातिवनचरो रणश्याघीदान्तो धरणीभरहर्तासुरनुत अमानी मानज्ञो निखिल जनपूज्यो हृदिशयो रमानाथो रामो रमतु मम चित्ते तु सततम्। इदं रामस्तोत्रं परममरदासेन रचितम्। उषःकाले भक्त्यादि पठति यो भावसहितं मनुष्यस्य क्षिप्रं जनिमृतिभयं तापजनकं परित्यज श्रेष्ठं रघुपतिपदं याति शिवदम्। इति श्रीरामचन्द्राष्टकं सम्पूर्णम्। विशुद्धं परं सच्चिदानन्दरूपं गुणाधारमाधारहीनं वरेण्यं महान्तं विभान्तं गुहान्तं गुणान्तं सुखान्तं स्वयं धाम रामं प्रवद्ये। शिवं नित्यमेकं विभुं तारकाख्यं सुखाकारमाकारशून्यं सुमान्यं। नित्यं महेशं कलेशं सुरेशं परेशं नरेशं निरेशं महेशं प्रपद्ये। यदा वर्णयत्कर्णमूलेऽन्तकाले शिवो राम रामेति रामेति काश्यां तदेकं परं तारकब्रह्मरूपं भजेऽहं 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 भजेऽहम्। महारत्नपीठे शुभे कल्पमूले सुखासीनमादित्यकोटिप्रकाशं सदा जानकी लक्ष्मणोपेतमेकं सदा रामचन्द्रं भजेऽहं भजेऽहम्। क्वणद्रत्नमञ्जीरपादारविन्दं लसन्मेखलाचारुपीताम्बराढ्यं महारत्नहारोल्लसत्कौस्तुभाङ्गं नदच्छच्चरी मञ्जरीलोलमालम्। लसच्चन्द्रिका स्मेरशोणाधराभं समुद्यत्पतङ्गेन्दुकोटिप्रकाशं नमद्ब्रह्मरुद्रादिकोटीररत्न स्फुरत्कान्तिनि राजराजाधिताङ्घ्रिम्। पुरप्राञ्जलीनाञ्जनेयादिभक्तान् स्वचिन्मुद्रया भद्रया बोधयन्तं भजेऽहं भजेऽहं सदा रामचन्द्रं त्वदन्यं न मन्ये न मन्ये न मन्ये। यदा मत्समीपं कृतान्तः समेत्य प्रचण्डप्रकोपैर्भटैर्भीषयेन्मां सदा विष्करोषि त्वदीयं स्वरूपं सदा पत्प्रणाशं सकोदण्डबाणम्। निजे मानसे मन्दिरे सन्निधेहि प्रसीद प्रसीद प्रभो रामचन्द्र ससौमित्रिणा कैकयीनन्दनेन स्वशक्त्यानुभक्त्या च संसेव्यमान। स्वभक्ताग्रगण्यैकपीशैर्महिषै अनेकैरनेकैश्च राम प्रसीद नमस्ते नमोऽस्त्वीश राम प्रसीद प्रसाधि प्रसाधि प्रकाशं प्रभो माम्। त्वमेवासि दैवं परं मे यदेकं सुचैतन्यमेतत्त्वदन्यं न मन्ये यतो भूदमेयं वियद्वायुतेजो जलोर्व्यादिकार्यं चरं चाचरं च। नमः सच्चिदानन्दरूपाय तस्मै नमो देवदेवाय रामाय तुभ्यं नमो जानकी जीवितेशाय तुभ्यं नमः पुण्डरीकाय ताक्षाय तुभ्यम्। नमो भक्तियुक्तानुरक्ताय तुभ्यं नमः पुण्यपुञ्जैकलभ्याय तुभ्यं नमो वेदवेद्याय चाद्याय पुंसे नमः सुन्दरायेन्दिरावल्लभाय। नमो विश्वकर्त्रे नमो विश्वहर्त्रे नमो विश्वभोक्त्रे नमो विश्वमात्रे नमो विश्वनेत्रे नमो विश्वजेत्रे नमो विश्वपित्रे नमो विश्वमात्रे। नमस्ते नमस्ते समस्तप्रपञ्च प्रभोगप्रयोगप्रमाणप्रवीण मदीयं मनस्त्वत्पदद्वन्द्वसेवां विधातुं प्रवृत्तं सुचैतन्यसिद्ध्यै। शिलापि त्वदङ्घ्रिक्षमासङ्गिरेणु प्रसादाधिचैतन्यमाधत्त राम नरस्त्वत्पदद्वन्द्वसेवा विधान सुचैतन्यमेतीति किं चित्रमत्र। पवित्रं चरित्रं विचित्रं त्वदीयं नराये स्मरन्त्यन्महं रामचन्द्र। भवन्तं भवान्तं भरन्तं भजन्तो लभन्ते कृतान्तं न पश्यन्त्यतोऽन्ते। स पुण्यः स गण्यः शरण्यो ममायं नरो वेदयो देवचूडामणिं त्वां सदाकारमेकं चिदानन्दरूपं मनोवागगम्यं परं धाम राम। प्रचण्डप्रतापप्रभावाभिभूत प्रभूतारिवीर प्रभो रामचन्द्र। बलं ते कथं वर्ण्यते देव बाल्ये यतो खण्डिचण्डीश कोदण्डदण्डः। दशग्रीवमुग्रं सपुत्रं समित्रं सरिद्दुर्गमध्यस्थरक्षो गणेशं भवन्तं विना रामवीरो नरो वा सुरो वा मरो वा जयेत्कस्त्रिलोक्याम्। सदा राम रामेति नामामृतं ते सदा राममानन्दनिष्यन्दकन्दं पिबन्तं नमन्तं सुदन्तं हसन्तं हनुमन्तमन्तर्भजेतं नितान्तम्। सदा राम रामेति रामामृतं ते सदा राममानन्दनिष्यन्दकन्दं पिबन्नन्वहं नन्वहं नैव मृत्यो पिभेमि प्रसादादसादात्तवैव। असीता समेतैरकोदण्डभूषैरसौमित्रिवन्द्यै प्रचण्डप्रतापै अलङ्केशकालैरसुग्रीवमित्रैररामाभिधेयैरलं दैवतैर्नः। अवीरासनस्थैरचिन्मुद्रिकाढ्यैरभक्ताञ्जनेयादितत्त्वप्रकाशै अमन्दारमूलैरमन्दारमालैररामाभिधेयैरलं दैवतैर्नः। असिन्धुप्रकोपैरवन्ध्यप्रतापै रबन्धुप्रयाणैरमन्दस्मिताढ्यै अदण्डप्रवासैरखण्डप्रबोधैररामाभिधेयैरलं दैवतैर्नः। हरे राम सीतापते रावणारे खरारे मुरारे सुरारे परेदि लपन्तं नयन्तं सदा कालमेवं समालोकयालोकयाशेषबन्धो। नमस्ते सुमित्रा सुपुत्राभिवन्द्य नमस्ते सदा कैकयी नन्दनेढ्य नमस्ते सदा वानराधीशवन्द्य नमस्ते नमस्ते सदा रामचन्द्र। प्रसीद प्रसीद प्रचण्ड प्रताप प्रसीद प्रसीद प्रचण्डारिकाल प्रसीद प्रसीद प्रसन्नानुकम्पिन् प्रसीद प्रसीद प्रभो रामचन्द्र। भुजङ्गप्रयातं परं वेदसारं मुदा रामचन्द्रस्य भक्त्या च नित्यं पठन् सन्ततं चिन्त्ययन् स्वान्तरङ्गे स एव स्वयं रामचन्द्र स धन्यः। इति श्रीरामभुजङ्गप्रयातस्तोत्रं सम्पूर्णम्। यस्मिंस्तु दिवसे राजा चक्रे गोदानमुत्तमम्। तस्मिंस्तु दिवसे शूरो युधाजित् समुपेयिवान्। पुत्रकेकेयराजस्य साक्षात् भरतमातुलः। दृष्ट्वा पृष्ट्वा च कुशलं राजानामिदम् अब्रवीत्। केकेयाधिपति राजा स्नेहात् कुशलमब्रवीत्। एषा कुशलकामोऽसि तेषां सम्प्रत्यनामयम्। स्वश्रियं मम राजेन्द्र द्रष्टुकामो महीपतिः। तदर्थमुपयातोऽहम् अयोध्यां रघुनन्दन। श्रुत्वा त्वहमयोध्यायां विवाहार्थं तवात्मजान् मिथिलामुपयातांस्तु त्वया सह महीपते। त्वरयाभ्युपयातोऽहं द्रष्टुकामस्वसुसुतम्। अथ राजदशरथः प्रियातिथिम् उपस्थितम्। दृष्ट्वा परमसत्कारै पूजार्हं समपूजयत्। ततस्तामुषितो रात्रिं सह पुत्रैर्महात्मभिः। प्रभाते पुनरुत्थाय कृत्वा कर्माणि कर्मवित्। ऋषिंस्तदा पुरस्कृत्य यज्ञवाटमुपागमत्। युक्ते मुहूर्ते विजये सर्वाभरणभूषितैः भ्रातृभिः सहितो रामः कृतकौतुकमङ्गलः। वसिष्ठं पुरतः कृत्वा महर्षीणम् अपरानपि पितुः समीपमाश्रित्य तस्थौ भ्रातृभिरावृतः। वसिष्ठो भगवानीत्य वैदेहमिदम् अब्रवीत्। राजा दशरथो राजन् कृतकौतुकमङ्गलैः पुत्रैर्नरवरश्रेष्ठ दातारमभिकाङ्क्षति। दातृप्रतिग्रहीतृभ्यां सर्वार्था प्रभवन्ति हि। स्वधर्मं प्रतिपद्यस्व कृत्वा वैवाह्यमुत्तमम् इत्युक्तपरमोदारो वसिष्ठेन महात्मना। प्रत्युवाच महातेजा वाक्यं परमधर्मवित्। कस्थितप्रतिहारो मे कस्याज्ञा सम्प्रतीक्ष्यते। स्वगृहे को विचारोऽस्ति यथा राज्यमिदं तव। कृतकौतुकसर्वस्वा वेदिमूलमुपागताः। मम कन्या मुनिश्रेष्ठ दीप्ता वह्नेरिवार्चिषः। सज्जोऽहं त्वत्प्रतीक्ष्मोऽस्मि वेद्यामस्यां प्रतिशितः। अविघ्नं कुरुतां राजा किमर्थमवलम्बते। तद्वाक्यं जनकेनोक्तं श्रुत्वा दशरथस्तदा। प्रवेशयामास सुतान् सर्वान् ऋषिगणानपि। ततो राजा विदेहानां वसिष्ठमिदमब्रवीत्। कारयस्व ऋषि सर्वमृषिभिः सह धार्मिक। रामस्य लोकरामस्य क्रियां वैवाहिकीं प्रभो। तथेत्युक्त्वा तु जनकं वसिष्ठो भगवान् ऋषिः। विश्वामित्रं पुरस्कृत्य शतानन्दं च धार्मिकम्। प्रपामध्ये तु विधिवत् वेदिं कृत्वा महातपाः। अलञ्चकारतां वेदिं गन्धपुष्पैः समन्ततः। सुवर्णपालिकाभिश्च छिद्रकुम्भैश्च साङ्कुरैः। अङ्कुराढ्यैः शरावैश्च। धूपपात्रैः सधूपकैः शङ्खपात्रैः सस्रुवैः सस्रुभिः पात्रैरघ्यार्भिपूरितैः लाजपूर्णैश्च पात्रीभिरक्षतैरभिसंस्कृतैः दम्भैर्समैः समास्तीर्य विधिवन्मन्त्रपूर्वकम् अग्निमादाय वेद्यां तु विधिमन्त्रपुरस्कृतम्। जुहावाग्नौ महातेजा वसिष्ठो भगवान् ऋषिः ततः सीतां समानीय सर्वाभरणभूषिताम् समक्षमग्नि संस्थाप्य राघवाभिमुखे तदा अब्रवीजनको राजा कौसल्यानन्दवर्धनम् इयं सीता मम सुता सहधर्मचरी तव प्रदीच्छ चैनां भद्रं ते पाणिं गृह्णीष्व पाणिना। पतिव्रता महाभागा छायेवानुगता सदा इत्युक्त्वा प्राक्षिपद्राजा मन्त्रपूतं जलं तदा साधु साध्विति देवानां ऋषीणां वदतां तदा देवदुन्दुभिर्निर्घोषः पुष्पवर्षो महानभूत्। एवं दत्त्वा तदा सीतां मन्त्रोदकपुरस्कृताम् अब्रवीजनको राजा हर्षेणाभिपरिप्लुतः। लक्ष्मणा गच्छ भद्रं ते ऊर्मिळामुद्यतां मया प्रतीच्छ पाणिं गृह्णीष्व मा भूत्कालस्य पर्ययः। तमेव मुक्त्वा जनको भरतं चाभ्यभाषत गृहाण पाणिं माण्डव्या पाणिना रघुनन्दन। शत्रुघ्नं चापि धर्मात्मा अब्रवीज्जनकेश्वरः श्रुतकीर्त्या महाबाहो पाणिं गृह्णीष्व पाणिना। सर्वे भवन्तः सौम्याश्च सर्वे सुचरितव्रताः पत्नीभिः सन्तु काकुत्स्था मा भूत्कालस्य पर्ययः। जनकस्य वचः श्रुत्वा पाणिं पाणिभिरास्पृशन् चत्वारस्ते चतसृणां वसिष्ठस्य मते स्थिताः। अग्निं प्रदक्षिणीकृत्य वेदिं राजानमेव च ऋषिंश्चैव महात्मानः स भार्या रघुसत्तमा। यथोक्तेन तथा चक्रुर्विवाहं विधिपूर्वकम् काकुत्स्थैश्च गृहीतेषु ललितेषु च पाणिषु पुष्पवृष्टिर्महत्यासी दन्तरिक्षात् सुभास्वरा दिव्यदुन्दुभिनिर्घोषैर्गीतवादित्रनिस्वनैः ननृतुश्चाप्सरसङ्घा गन्धर्वाश्च जगुः कलं विवाहे रघुमुख्यानां तदद्भुतमदृश्यत। ईदृशो वर्तमाने तु तूर्यो धुष्टनिनादिते त्रिरग्निं ते परिक्रम्य ऊहुर्भार्यां महौजसः। अथोपकार्यां जग्मुस्ते सभार्या रघुनन्दनाः राजाप्यनुययौ पश्यन् सर्षिसङ्घः स बान्धवः। इत्यार्षे श्रीमद्रामायणे वाल्मीकीय आदिकाव्ये बालकाण्डे 370 सर्गाः। वामाङ्कस्थितजानकी परिलसत्कोदण्डदण्डं करे चक्रं चोर्ध्वकरेण बाहुयुगले शङ्खं शरं दक्षिणे बिभ्राणां जलजातपत्रनयनं भद्राद्रिमूर्धस्थितं केयूरादिविभूषितं रघुपतिं सौमित्रियुक्तं भजे। श्रीमच्चन्दनचर्चितोन्नत कुचव्यालोलमालाङ्कितां ताटङ्कद्युतिसत्कपोलयुगलां पीताम्बरालङ्कृतां काञ्चीकङ्कणहारनूपुरलस कल्याणदामान्वितां श्रीवामाङ्कगतां सरोरुहकरां सीतामृगाक्षीं भजे। द्विभुजं स्वर्णवपुषं पद्मपत्रनिभेक्षणं धनुर्बाणधरं धीरं रामानुजमहं भजे। कौसल्या सुप्रजा रामा पूर्वा सन्ध्या प्रवर्तते उत्तिष्ठ नरशार्दूला कर्तव्यं दैवमाह्निकम्। उत्तिष्ठोत्तिष्ठ गोविन्द उत्तिष्ठ गरुडध्वजा उत्तिष्ठ कमलाकान्ता त्रैलोक्यं मङ्गलं कुरु। वन्दे श्रीरघुनन्दनं जनकजानेत्रासिताम्भोरुहं प्रालेयाम्बुमनल्पमञ्जुलगुणं पद्मासनोद्भासिनं चक्राब्जेषु शरासनानि दधितं हस्तारविन्दोत्तमैः श्रीमन्मारुतिपूजिताङ्घ्रियुगलं भद्राद्रिचिन्तामणिं। श्रीरामचन्द्रवरकौमुदिभक्तलोका कल्पाख्यवल्लरिविनम्रजनैकबन्धो कारुण्यपूरपरिपूरितसत्कटाक्षे भद्राद्रिनाथदयिते तव सुप्रभातम्। अम्लानभक्तिकुसुमामलिनाप्रदीपाः सौधाञ्जयत्यविरला गुरुधूमराजिः नाकं सृशन्ति धरणि सुरवेदनादाः भद्राद्रिशेखर विभो तव सुप्रभातम्। सान्द्रोडु रम्य सुषुमान विभाति राजा दीनो यदा गतवसुर्मलिनान्तरङ्गः दैन्यं गता कुमुदिनी प्रियविप्रयोगात् भद्राद्रिशेखर विभो तव सुप्रभातम्। पूर्वादिपीठ मदितिष्ठति भानुबिम्बं गाढं प्रियातितिमिरं ककुभप्रसन्नाः त्वत्साङ्गतं खगरुतैः कदयन्ति मन्द्रौ भद्राद्रिशेखर विभो तव सुप्रभातम्। आदित्यलोलकरलालनजातहर्षा सा पद्मिनी त्यजति मासकृदास्य मुद्राम् भृङ्गावली विशति चाटुवचा सरोजौ भद्राद्रिशेखर विभो तव सुप्रभातम्। प्रालेयबिन्दुनिकरा नवपल्लवेषु बिम्बाधरे स्मितरुचिं तव संवदन्ति। आयान्ति चक्रमिथुनानि गृहस्थभावम्। भद्राद्रिशेखर विभो तव सुप्रभातम्। आनेतुमास्य पवनं तव सत्सुगन्धी माल्यानि जाति कुसुमानि सरोरुहाणि। आमर्दयन् सुरभिगन्धमहोभिवाति भद्राद्रिशेखर विभो तव सुप्रभातम्। गोपीकराकलितमन्दनरम्यनादाः गोपालवेणुनिनदेन समं प्रवृत्ताः। दुन्वन्ति हंसमिथुनानि तुषारपक्षान् भद्राद्रिशेखर विभो तव सुप्रभातम्। स्तम्भेरमाबुभयपक्षविनीतनिद्राः कर्षन्ति ते कलितघीङ्कृतिशृङ्खलानि। वाहामुखोष्ममलिनीकृतसैन्धवांसाः भद्राद्रिशेखर विभो तव सुप्रभातम्। श्रीवन्दिनस्तव पठन्ति च मञ्जुकण्ठैः रम्यावधानचरितान्यमृतोपमानि। मन्द्रं नदन्ति मुरुजा शुभशङ्खनादैः भद्राद्रिशेखर विभो तव सुप्रभातम्। उत्तानकेतनरधारवयो महेशाः शुद्धोक्षवाहनगता वसवोऽपि सिद्धाः। द्वारे वसन्ति तव दर्शनलालसास्ते भद्राद्रिशेखर विभो तव सुप्रभातम्। चक्राङ्गवाहविधिरेषु सुरेश्वरोऽयं देवर्षिभिर्मुनिगणैः सह लोकपालैः। रत्नोपदाञ्जलिभरोऽभिमुखं समास्ते भद्राद्रिशेखर विभो तव सुप्रभातम्। दातुं भवान् विविधगोधनरत्नपूगान् आलोकनाय मुकुरादिशुभार्दपुञ्जान्। आदाय देहलितले त्रिदशानिषण्णाः भद्राद्रिशेखर विभो तव सुप्रभातम्। गोदावरी विमलवारि समुद्भवानि निर्हारि पुष्पविसराणि मुदाहरन्तः। शुश्रूषया तव बुधाः प्रतिपालयन्ति भद्राद्रिशेखर विभो तव सुप्रभातम्। एलालवङ्गवरकुङ्कुमकेसराज्यैः पुन्नागनागतुलसीवकुलादिपुष्पैः नीतासुतीर्थकलशाभिषेचनाय भद्राद्रिशेखर विभो तव सुप्रभातम्। कस्तूरिकासुरभिचन्दनपद्ममालाः पीताम्बरं च तडिदाभमनल्पमूल्यम्। सज्जीकृतानि रघुनायकमञ्जुळानि भद्राद्रिशेखर विभो तव सुप्रभातम्। केयूरकङ्कणकलापकिरीटदेवा चन्दाङ्गुलीयकमुखा नवरत्नभूषाः। राजन्ति तावकपुरो रविकान्तिकान्ताः भद्राद्रिशेखर विभो तव सुप्रभातम्। गोदावरी सलिल संप्लव निर्मलांगाः दीप्तोर्ध्वपुण्ड्रतुलसी नलिनाक्षमालाः श्रीवैष्णवास्तव पठन्ति विबोधगाधाः भद्राद्रिशेखर विभो तव सुप्रभातम्। स्वर्लोकवारवनिता सुरलोकतोमी रम्भादयो विमलमङ्गलकुम्भदीपैः सङ्गीभवन्ति भवदङ्गणपूर्वभागे भद्राद्रिशेखर विभो तव सुप्रभातम्। सीताप्रवालसुमनोहरपाणियुग्मा संवाहितात्मपदपङ्कजपद्मनेत्रा सौमित्रिसादरसमर्पितसौम्यशय्या भद्राद्रिशेखर विभो तव सुप्रभातम्। श्रीशेषतल्पशरणागतरक्षकार्का वंशे निशाचरवधाय कृतावतारा पादेभ्यरेणुहृतगौतमदारशापा भद्राद्रिशेखर विभो तव सुप्रभातम्। पाठीनकूर्मकिटिमानुषसिंहवेषा कुब्जावतार भृगुनन्दन राघवेन्द्र तालङ्ककृष्णयवनान्तकबुद्धरूपा भद्राद्रिशेखर विभो तव सुप्रभातम्। ब्रह्मादिसर्वविभुदांस्तव पादभक्तान् सम्पुल्लतामरसभासुरलोचनाद्यैः आनन्दयस्वरिपुशोधनचापधारिन् भद्राद्रिशेखर विभो तव सुप्रभातम्। तल्पं विहाय कृपया वरभद्रपीठम् आस्ताय पूजनमशेषमिदं गृहीत्वा भक्तानशेषभुवनानि च पालयस्व भद्राद्रिशेखर विभो तव सुप्रभातम्। कुन्दसुन्दरदन्तपङ्क्तिविभासमानमुखाम्बुजं नीलनीरदकायशोभितजानकीतटदुज्ज्वलम् शङ्खचक्रशरासनेषु विराजमानकराम्बुजं भद्रभूधरशेखरं प्रणमामि रामसुधाकरम्। अव्यसम्भवशङ्करादिभिरर्चिताङ्घ्रिपयोरुहं मेरुनन्दनभद्रतापसमानसाब्जदिवाकरम् नम्रभक्तजनेष्टदायक पद्मपीठसमास्थितं गौतमीक्षणलालसं प्रणमामि रामसुधाकरम्। भीतभानुतनूभवार्तिनिवारणातिविशारदं पादनम्रविभीषणाहितवैरिराज्यविभूतिकं भीमरावणमत्तवारण सिंहमुत्तमविक्रमं भद्रभूधरशेखरं प्रणमामि रामसुधाकरम्। घोरसंस्कृतिदुस्तराम्बुदि कुम्भसम्भवसन्निभं योगिवृन्दमनोरविन्दसुकेसरोज्ज्वलषट्पदं भक्तलोकविलोचनामृतवर्तिकायितविग्रहं भद्रभूधरशेखरं प्रणमामि रामसुधाकरम्। भूसुताचिररोचिषं वरसत्पदैकविहारिणं तापनाशनदीक्षितं नतचातकावलिरक्षकं। చిత్రచాపకృపాంబుమండల నీల విగ్రహ భాసురం భద్రభూధరశేఖరం ప్రణమామి రామపయోధరం ప్రణమామి రామపయోధరం ప్రణమామి రామపయోధరం. ఇతి భద్రాద్రిరామ సుప్రభాత స్తోత్రం సంపూర్ణం.